ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ गीता ध्यानम्। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु देव्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपाः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं। भीष्मद्रोणतडा जयद्रथजला गान्धारनीलोत्पला शल्यग्रा अवधि कृपेण वहनि कर्णेन वेलाकुला अश्वत्थामविगर्णघोरमकरा दुर्योधनावर्तिनी सोदीर्णा खलु पाण्डवैरननदी कैवर्तः केशवः पाराचर्यवचः सरोजममलं गीतार्थगन्धोत्कटम् नानभ्यर्नगकेशरम् हरिकथा सम्बोधनाबोधितं लोके सज्जनसड्पदैरगरः बेबीयमानं मुधा भूयाद्भारतपङ्कजं कलिमलभ्रत्वांसि न श्रेयसे मूखं करोति वाचालं पङ्गुर्लङ्घयते गिरिं यत्कृपातमहौ वन्दे परमानन्दमाधवम्। गीताशास्त्रमिदं पुण्यं ह्यः पठेत् प्रयतः पुमान् विष्णो पदमवाप्नोति भयशोकादिवर्जितः गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति पापानि पूर्वजन्मकृतानि च मलनिर्मोषणं पुंसां जलस्नानं दिने दिने सकृद्गीताम्बसिस्नानं संसारमलनाशनं गीतासु गीता कर्तव्य किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माविनिश्रुता भारतामृतसर्वस्वं विष्णोर्वक्त्रात् विनिश्रुतं गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावाः दोग्धा गोपालनन्दनः पार्थो वत्ससुधी भोक्ता दुःखं गीतामृतं मगधे एकं शास्त्रं देवकी पुत्रकीदम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकन्तस्य देवस्य सेवा शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभृत्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यां सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुर्सुरसुरागणाः देवाय तस्मै नमः इति श्रीगीताध्यानं समर्पणम्। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ
प्रथमोऽध्यायः अर्जुनविषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुयुत्सवः मामहः पाण्डवाश्चैव किमकुर्वद सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढन् दुर्योधनस्तथा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैदां पाण्डुपुत्राणाम् आचार्यमगतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजस्य वीर्यवान् पुरुजत्कुन्दिभोजस्य शैबश्च नरपुङ्गवः युधमन्युस्य विक्रान्तः उत्तमौजास्य वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकन्तु विशिष्टाये दानि बोधत्वितोत्तम नायका मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते भवान् भीष्मस्य कर्णश्च कृपश्च समिजिञ्जयः अश्वत्थामा विकर्णश्च सौमदस्तिस्तथैव च अन्ये च भगवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तन्तिदमे तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादौ विनश्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः सङ्गाश्च वीरस्य गणवानकगोमुखाः सगसैवाप्य अन्यन्त शतसप्तसु मुलोऽभवत् ततः स्वेदयर्युक्ते मगधी स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ पृथक् मधुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं तत्मौ महासङ्गं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासाः शिखण्डी च महारथाः तिष्ठद्युम्नो विराटश्च सात्यकिच्छापराजितः द्रुपदो द्रौपदेयाश्च सर्वसप्रथिवीपते सौभद्रस्य महाबाहुः सङ्घान् दद्मुः पृथक् पृथक् सघोषोदार्धराष्ट्राणां हृदयानि व्यदरात् तपश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अदव्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कविध्वजः प्रवृत्ते शस्त्रसंवादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तथा वाक्यम् इदमागमहीपदे अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युता यावदेन्दान्ध्रीक्षेक्षं योद्धुकामानवस्थितान् कैर्मह्या सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् वेक्ष्येऽहं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः
सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेदान् कुरूनिधि तत्र पश्यस्थितान् वार्ताः पितॄनदपितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा सुसुरान् सुहृदैश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टाः विषिदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेवं स्वजनं कृष्ण युधिष्ठिरं समुपस्थितं सीषन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संस्तदे अस्ता त्वच्चैव परिदह्यते न च शक्नोऽभ्यवस्थातुं भ्रमादेव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राजेन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षिषन्नः राज्यं भोगसुखानि च तयेमवस्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्यपितरः पुत्रः तथैव च पितामहाः मातुला स्वसुरा पौत्राः शाला सम्बन्धिनस्तदा एतन्न अन्धुमिच्छामि किनोऽथोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेते किन्नु महीकृते निहत्य धातराष्ट्रान्नः कपीर्तिस्वजनार्दन पापमेवाश्रये तस्मान् अद्वैतानदायिनः तस्मान्नार्गवयम् अन्धुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं ये कथम् अत्वा सुखिनः स्याम माधव यत्यप्येतेन पश्यन्ति लोभोपगतचेतसः कुलक्षकृतं दोषं मित्रद्रोहे च पादकं कनग्नेयमस्माभिः पापदस्मान्निवर्तितं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिवर्त्युते अधर्मभिभवत् कृष्ण प्रदुष्यन्ति कुलश्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानन् कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियः दोषैरेतैः कुलज्ञानं वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्मस्य शाश्वताः उच्चन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ व्यासो भवति स्यनुसुषुमा अगोभादमगत्भावं कर्तुं व्यवसिता वयं यत्राजसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकाराम् असस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे अन्युगो तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वर्जुनः सङ्गे रथोपस्थ उपाविशत् विसृज्य ससुरं चापं लोकसंविघ्नमानसः ॐ तत्सदि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तन्तता कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं
विषिदन्दमिदौ वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यदुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैप्यामास्मकमपार्थ नैतत्त्वय्युपपद्यते सूत्रं हृदय दुर्बल्यं त्यक्तोदिष्टपरन्दव अर्जुन उवाच कथं भीष्ममगं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि भोजार्हावरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भक्ष्यमाभिगलोके हत्वार्थकामास्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिक्तान् न चैतद्विद्मः करन्नो गरीयः यद्वा जयामे यदि वा न जयोयुः यानेव अत्वा न जिजीविषामः तेव स्थिता प्रमुखे धार्तराष्ट्रः कार्पण्यदोषो भगतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेतः यच्छ्रेयस्यान्निश्चितं ब्रूहिदन्मे शिष्यस्तेगं साधिमान् त्वां प्रपन्नम् न हि प्रपश्यामि ममामुनुद्यात् यच्छोगमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपद्मवृद्धं राजं सुराणामपि चाधिपत्यं सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्दव न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषिदन्तमिदौ वचः श्रीभगवानुवाच अचोद्यनन्वसोषस्त्वं प्रज्ञावादां च भाषसे कदा सुंश्च नानुशोचन्ति पण्डिताः न त्वेवागञ्जादुनासं न त्वन्नेमे जनाधिपः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यदा देहे कौमारै यौवनञ्जर तदा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रात् स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यः तांसि तिक्षस्व भारत यं मे न व्यदयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुगन्धीरं सोमृतत्वाय कल्पते नासदो विद्यते भावाः नाभावो विद्यते सदः उभयोरपि दृष्टोऽन्तः त्वनयो तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं तदं विनाशमव्ययस्यास्य न क्वचित् कर्तुमर्हसि अन्धवन्द इमे देहाः नित्यत्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युत्यस्व भारत ययेनौ वेति हन्तारं यश्चैनं मन्यते हदम् उभौ दौ न विजानीतः नायं मन्ति न अन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न अन्यते अन्यमाने शरीरे वेदाविनाशिनं नित्यं ययनेमजमव्ययं कथं स पुरुषः पार्थ गङ्गदा यदि स अन्तिकं वासांसि जीर्णानि यदा विगाय नवानि गृह्णाति नरोपराणि तदा शरीराणि विगाय जीर्णान् अन्यानि शय्यादि नवानि देहि नैनं चिञ्चन्ति शस्त्राणि नैनं दगति भावः न चैनं क्लेद अन्त्यापः न सोयदि मारुतः अच्छेद्योऽयमदव्योऽयम् अक्लेशोऽसोष्य एव च
नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेव विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यते मृतं तथापि त्वं महाभागो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपर्यार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तानि धनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कच्चिदेनम् आश्चर्यवत् वदति दैव चान्यः आश्चर्यवच्नमन्यः शृणोति श्रुत्वा ज्ञेयं वेद न चैव कच्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विगन्तुमिमर्हसि धर्म्यातेयुच्चाश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदुरुच्छाय शोभवर्णं स्वर्गद्वारामवावृतम् सुखिनः क्षत्रिया पार्था लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रमाण करिष्यति ततः स्वधर्मं कीर्तिं च हित्वा पाममवाप्स्यसि अकीर्तिं चाभिभूतानि कथयिष्यन्ति देयं भवितस्य अत्र शोषोपबन्धं स्वर्गद्वारामवावृतं सुखिनः क्षत्रिया पार्था लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रमाण करिष्यति ततः स्वधर्मं कीर्तिं च हित्वा भामामवाप्स्यसि अकीर्तिं चाभिभूतानि कथयिष्यन्ति देव्ययां सम्भावितस्य सा कीर्तिः मरणादतिरिष्यते वायाद्राणादुपरदं मांसन्ते त्वं महारथाः येषाञ्च त्वं बहुमतः भूत्वा याससि राघवम् अवाच्यवादां च बहून् वदिष्यन्ति अवाच्यवादां च बहून् वदिष्यन्ति तवायुधाः निन्दन्तस्तव सामर्थ्यं ततो दुःखधरन्मुखिम् हतो वा प्राप्स्यसि स्वर्गं जित्वा भोक्ष्यसे महिं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा देवी एष एषा देवी गीता साङ्गे बुद्धियोगत्विमां शृणु बुद्धये युक्तया बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमणासोऽसि प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते मगधो भयात् त्रयसात्मिका बुद्धिः एकैकगुणन्दना बहुशः यनान्तस्य बुद्धयो व्यवसायिनाम् यामिमां पुष्पिता वाचं प्रवदन्यविभष्टितः वेदवादारता पार्थ नान्यतस्थितिवादिनः कामात्मनः स्वर्गपराः जन्मकर्मफलप्रदं क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां दयाभगतचेतसां व्यवसायात्मिका बुद्धिः समादौ न विधीयते त्रैगुण्यविषया भेदाः निःश्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् एव नर्थ उदभने सर्वतः संलुधोदतेगे तावान् सर्वेषु वेदेषु ब्रह्मणस्य विजानतः
कर्मण्येवाधिकारस्ते मा बलेषु कदाचन मकर्मबलये दुर्भोगो मा ते सङ्गो स्वकर्मणि योगस्तः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समा भूत्वा समर्थयोगयुज्यते दूरनेयवनं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणमन्विच्य कृपाणः फलहेतवः बुद्धियुक्तो जगातीह उभे सुकृतदुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा देमोगकलिहं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं सोदव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्नादे यदा स्थास्यति निश्चला समाधवचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितदिक्किं प्रभाषेश किमसीदौ व्रजेद किम् श्रीभगवानुवाच प्रजहाति यदा कामन् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना दुष्टगा स्थितप्रज्ञस्तथोच्यते दुःखे स्वनुद्विग्नमनः सुखेषु विगतस्पृगः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्र न विस्नेहः तत्तः प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततोऽपि कौन्तेय पुरुषस्य विभस्थितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्य युक्ता आसीद मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषु भजायते सङ्गासञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रांशत् बुद्धिनाशः बुद्धिनाशः प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियश्चरन् आत्मवैश्चर्यविदे आत्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो यासु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न च युक्तस्य भावना न च भावयः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां विचरतां यन्मनोनुविधीयते ततस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्मात् यस्य महाभागो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्यां जाग्रति संयमि यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः आभूर्यमाणमसलप्रतिष्ठं समुद्रमावा प्रविशन्ति यत्वत् तत्त्वात् कामायं प्रविशन्ति सर्वे शशान्तिमाप्नोति न कामकामी विहाय कामन्यः सर्वान् भूमश्शरति निःस्पृहः निर्ममो निरहङ्कारः सशान्तिमधिगच्छति एषा भ्रामे सिद्धिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वास्य मन्दकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु
ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः। अद तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच जायसि चेत् कर्मणस्ते मदा बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिर्मोहयसीव मे तदेकौ वद निश्चित्य येन श्रेयोगमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन संज्ञानां कर्मयोगेन योगिनां न कर्मणाम् अनारम्भा नैष्कर्म्यां पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कच्चिक्षणमपि जातु तिष्ठत्य कर्मकृते कार्यदेयवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस्य उच्यते। यस्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते निदयं कुरु कर्म त्वं कर्म ज्यायो यकर्मणः शरीरयात्राभिचते न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तङ्गः समाचर सगयज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रशविष्यत्वा एष वोदिष्ट कामधुक् देवान् भवाय दानेन ते देवा भवयन्तु वा परस्परं भावयन्तः श्रेयो परमवाप्स्यत इष्टान् भोगानि वो देवाः तस्यान्ते यज्ञभाविताः तैर्धत्तनप्रदायैभ्यः यो भुङ्क्ते स्तेन एव सः यज्ञशिष्टासिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वहं पापाः ये पचन्त्यात्मकारणात् अनाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवौ विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयदीहयाः यः युरिन्द्रिया रामः मोहं पार्था स जीवति यत्स्वात्मरतिरेव स्यात् आत्मतृप्तस्य मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कच्चिदर्धव्यपाश्रयः तस्माद् असक्तः सततं कार्यं कर्म समाचर असक्तो ययसरं कर्म परमाप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रममेवापि सम्पश्यत्कर्तुमर्हसि यत्यथा सरति श्रेष्ठः तत्तदेवोदरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नावाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि केहन्न वर्तेयं यादु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं सङ्गरस्य च कर्ता स्याम् उभयन्यामिमा प्रजाः सक्तः कर्माणि विद्वांसः यदा कुर्वन्ति भारत
कुर्यात् विद्वांस्तथा सक्तः चिकीर्षु लोकसङ्ग्रहं न बुद्धिभेदं जानेयत् अज्ञानं कर्मसङ्गिनं दोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाभावो गुणकर्मविभागयोः गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृते गुणसम्मूढाः सज्जन्ते गुणकर्मसु तनः कृष्णविदो मन्दन् कृष्णविन्दा विचालयेत् मयि सर्वाणि कर्माणि सन्न्यास्यात्मचेतसा निरासे निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मदमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावान्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ये त्वे तदप्यसूयन्तः नानुतिष्ठन्ति मे मदम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः शत्रुसंश्रेष्टते स्वास्याः प्रकृते ज्ञानवानपि प्रकृतिव्यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियास्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितौ तयो न वचमाकच्छेदौष्यस्य परिबन्धिनौ श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अतः केन प्रयुक्तोऽयं पावञ्चरति पूरुषः अनिच्छन्नपि वार्ष्णेय फलाधिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एषः रजो गुणसमुद्भवः महासनो महापाप्मा विद्येनमिह वैरिणम् धूमेन व्रियते वह्निः यदादर्शो मलेन च यदोल्बेन वृतो गर्भः तदा तेनानमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनम् तस्मात् स्वमिन्द्रियान् यादो नियम्य भरतर्षभ पाप्मानां व्रजहीयेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परन्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धे परं भूत्वा संस्थप्यात्मानमात्मना जगि शत्रुं महाभागो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानाहमं ह्यहं विवस्वान्मनवे ब्राह मनुरिक्ष्वागवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजस्य यो विदुः सकालेनेगमगधा योगो नष्टः परन्दभ स एवायं मया देत्या योगः प्रोक्ता पुरातनः भक्तोऽसि मे सहा चेति रहस्यं ये यदादुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयं त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यागौ वेद सर्वाणि न त्वौ वेत्थ परन्तप
अजोऽभिसन्नव्ययात्मा भूतानामीश्वरोऽभिसन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवैयो वेति तत्त्वदः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः भगवो ज्ञानतपसा भूतमद्भावमागताः ये यदा मां प्रपद्यन्ते तांस्तैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्तैक देवताः क्षिप्रमे मानुषे लोके सिद्धिर्भवति कर्मज चादुर्वर्ण्यं मया दृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्बन्ति न मे कर्मबले स्पृहा इति मायोऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरविमुमुक्षुभिः गुरुकर्मैव तस्मात् त्वं पूर्वधरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्मा प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभान् कर्मणो यपि बोद्धव्यं च स कर्मणो यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां तमहुः पण्डितं बुधाः त्यक्त्वा कर्मबलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्याभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदुरुच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानवस्थितचेतसः यज्ञाय चरसः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म अविः ब्रह्माग्नौ ब्रह्मणोहुतं ब्रह्मैवदेन गन्धव्यं ब्रह्मकर्म समाधिनः दैवमेव परे यज्ञं योगिनः पर्युभाषते ब्रह्मज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्राणीन्द्रियाण्यन्ये संयमग्निषु जुह्वति सप्तादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्यज्ञास्तभोजज्ञः यो यज्ञास्तथा परे स्वाद्ययज्ञानयज्ञाच्चः यतयः संसितौ व्रताः अपने जुह्वति प्राणे पानं तथा परे प्राणपानगतिरुत्वा प्राणायामपरायणः अपरे नियताहारः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येतयज्ञविदः यज्ञक्षपिदकल्मषाः
यज्ञशिष्टामृतभुजः यान्ते ब्रह्म सनातनं नायल्लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञाः विदधा ब्रह्मणो मुखे कर्माजन् विद्धि तान् सर्वन् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद् यज्ञात् ज्ञानयज्ञात् परन्तप सर्वं कर्मखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहं ये वै यासति पाण्डव येने भूतान्यशेषेण त्रक्षयस्यात्मन्यदो मयि अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजनं सन्दरिष्यसि यदैतांसि समिद्धोऽग्निः भस्मसात् गुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तदा न हि ज्ञानेन तदृशं पवित्रमिह विद्यते तस्वयौ योगसंसिद्धगा कालेनात्मनि विन्दति श्रद्धावान् ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञाश्च सद्दानाश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणां ज्ञानसञ्जिन्न संशयम् आत्मवन्दनकर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्संज्ञानसिनात्मनः सित्वैनं संशययोगम् अधिष्ठोदिष्ट भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः अथ पञ्चमोऽध्यायः कर्मसन्न्यासयोगः अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संशसि यस्येतयोरेकं तन्मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयस्स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाभागो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगो पृथक् प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलं यत्सङ्ख्यैः प्राप्यते स्थानं तद्योगैरभिगम्यते एकं साङ्ख्यं च योगं च यः पश्यति तपश्यति सन्न्यासस्तु महाभागो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्वविद् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वभान् स्वसान् प्रलभन् विसुरन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियादेषु वर्तन्ते इति धारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति या लिप्यते न स पापेन पद्मपत्रविमाम्बसा
कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति लङ्घन् त्वत्त्वात्मशुद्धये युक्तः कर्मबलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुगौ वशि नवत्वारे पुरे देये नैव कुर्वन्न कारयन् न कर्तृत्वन्न कर्माणि लोकस्य सृजयत् प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतौ विभुः अज्ञानेन वृतं ज्ञानं तेने मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषाणासिदमात्मनः तेषामादिव्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानः तन्निष्ठा तत्परायणः गच्छन्ति पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः विद्या विनय संबंधे ब्रह्मणे कवि अस्तिनि सुनिसैव स्वभागे च पंडितः समदर्शिनः इगैव दर्जितः सर्गः येषां साम्ये सिदं मनः निर्दोषं समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नो द्विज प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः वाक्यस्पर्शे स्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षमश्नुते ये हि संस्पर्शदा भोगाः दुःखयोनय एव ते आत्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति एव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवौ वेगं स युक्तः स सुखी नरः योऽन्धः सुगोन्धरारामः तदन्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नत्वैदाय दत्मानः सर्वभूतायिते रताः कामक्रोधावियुक्तानां यदि नायदचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्भाग्यान् चक्षुश्चैवान्तरे प्रभोः प्राणपानौ समौ कृत्वा नाशाप्यन्तरचारिणौ यदेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छभयक्रोधः यः सदा मुक्त एव सः भोक्तारयज्ञतपसां सर्वलोकमहेश्वरं सुकृतं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। ॐ अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगन्तो विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरोक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते
यदा हीनेन्द्रियादेशो न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उत्तरेतात्मनात्मानं नात्मनामवसाययेत् आत्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्ततात्मैव शत्रुवद् जितत्मानप्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानवमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टात्मकाञ्चनः सुकृन्मित्रार्युदासीनमध्यस्तत्वेष बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानां रहसि स्थितः एकाकी यदचित्तात्मा निराशीरपरिग्रहः सुतौ देशो प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नादिनीचं शैलाजिनकुशोत्तरं तत्रैकक्रमणः कृत्वा यदचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चनवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीद मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिर्निर्वाणपरमां मत्संस्थामधिगच्छति नात्यस्नतस्तु योगोऽस्ति न चैकान्तमनस्नतः न चादिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहाराविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यदा दीपो निवातस्तः नेङ्गते शोभमां स्मृता योगिनो यदचित्तस्य युञ्जतो योगमात्मनः यत्रो परमदे सिद्धं निरुत्य योगसेवया यत्र सैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यान्तिकै यत्तत् बुद्धिग्राह्यमदिन्द्रियं वेति यत्र न शैवायं सिततश्चलति तत्त्वतः यल्लब्ध्वा चापरल्लाभं मन्यते नाधिकण्ठतः यस्मिन् स्थितो न दुःखेन गुरुणाभिविशाल्यते तौ विद्यान् दुःखसंयोगवियोगैयोगसंनिधं सनिश्चयेन योक्तव्यः योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनस्सैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेत् बुद्ध्या धृति गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्ययतत् आत्मन्येव वचन्नयेत् प्रशान्तमनसं येनं योगिनं सुखमुत्तमम् उपैति सन्दरजसं ब्रह्मभूतामकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शं
अत्यन्तं सुगमश्नुते सर्वभूतास्तमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितौ यो मां भजत्योगत्मवस्थितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखौ वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच यो योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि सञ्चलत्वा स्थितिं स्थिरां सञ्चलमिमनः कृष्ण प्रमादे बलवत्तृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहञ्चलम् अभ्यासेनेदु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगः दुष्प्रभा इति मे मतिः वश्यात्मनतु यतता सख्यो वाप्तुमुपायतः अर्जुन उवाच अयदि श्रद्धयो भेदः योगश्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भयविप्रष्टः छिन्नाप्रमिव नश्यति अप्रदिष्टो महाबाहो विमूढो ब्रह्मणः पदि एतन्मे संशयं कृष्ण चेतुमर्हस्य चेतसः त्वदन्यः संशयस्यास्य चेता न व्युपपद्यते श्रीभगवानुवाच पार्था नैवेगनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कच्चित् दुर्गतिं तद गच्छति प्राप्य पुण्यकृतलोकान् उषित्वा शाश्वती समाः सुषीणां श्रीमदङ्केगे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धौ गुरुनन्दन पूर्वाभ्यासेन तेनैव ह्रियते यवशोऽपि सः जिज्ञासुरभियोगस्य सप्तब्रह्मादिवर्तते प्रयत्नात् यतमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्धः ततो याति पराङ्गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मदोदितः कर्मिभ्यश्चाधिको योगी तस्मात् योगी भवार्जुन योगिनामापि सर्वेषां मत्कथेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः श्रीकृष्णार्पणमस्तु।